ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ಬುಧವಾರದ ದಿನ ಶ್ರೀ ಗಣಾಧೀಶ ಅಂದರೆ ಗಣಪತಿ ದೇವರನ್ನು ಆರಾಧಿಸುವ ದಿನ ಈ ಬುಧವಾರ ನಾವು ಗಣಾಧೀಶ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಈ ಮಂತ್ರವನ್ನು ಬರೆದವರು ಬೇರೆ ಯಾರೂ ಅಲ್ಲ ಸ್ವತಃ ಗಣಾಧೀಶ ದೇವರ ತಂದೆ ತಾಯಿಯರಾದ ಶ್ರೀ ಶಿವಶಕ್ತಿಯರು ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಸುಖ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಧನಧಾನ್ಯ ವೃದ್ಧಿಯಾಗುತ್ತದೆ ಮತ್ತು ಯಾವ ಫಲ ಬೇಕೋ ಆ ಫಲ ದೊರೆಯುತ್ತದೆ ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿದಿನ ಕೇಳಿದರೆ ಭವಿಷ್ಯತ್ತಿನಲ್ಲಿ ಯಾವತ್ತು ಸುಖವೇ ತುಂಬಿರುತ್ತದೆ ಹಾಗಾಗಿ ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿದಿನ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿ ಬಂಧುಗಳೇ ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ ನೆಗಡಿ ಬಂದಾಗ ತಲೆನೋವು ಬರುವುದು ಸಾಮಾನ್ಯ ನೆಗಡಿ ತಲೆನೋವಿಗೆ ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ ಒಂದು ಕರ್ಪೂರವನ್ನು ತೆಗೆದುಕೊಂಡು ಅದನ್ನು ತುಪ್ಪದಲ್ಲಿ ಚೆನ್ನಾಗಿ ತೆಗೆದುಕೊಳ್ಳಿ ನಂತರ ಇದನ್ನು ತಲೆಗೆ ಹಚ್ಚಿಕೊಳ್ಳಿ ಹೀಗೆ ಮಾಡುವುದರಿಂದ ತಲೆ ನೋವು ಕಡಿಮೆಯಾಗುತ್ತದೆ ಬಂಧುಗಳೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಒತ್ತಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರ ಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಶ್ರೀ ಗಣಾಧಿಶಾಯ ನಮಹಾ ಎಂದು ಕಾಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ ಭವಿಷ್ಯತೀಚೌೌಖ್ಯಸ್ಯ ಪಠತೇ ಶ್ರಣ್ವತೇ ಪ್ರದಮ್ धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वम् लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वम् लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् थनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् थनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वम् लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वम् लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् नधान्यादिकम् सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् नधान्यादिकम् सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् थनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वम् लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वम् लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वम् लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वम् लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् खनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् खनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वम् लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वम् लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वम् लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् थनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वम् लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकम् सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम् भविष्यति च सौख्यस्य पठते शृण्वते प्रदम् धनधान्यादिकं सर्वं लभते तेन निश्चितम्